ॐ विष्णवे नमः। श्रीविष्णुस्तोत्रम्। जय कृष्णाय हरये विष्णवे जिष्णवे नमः। ऋषिकेशाय जगत्तात्रे अच्युताय महात्मने नमः पङ्कजनाभाय नमः पङ्कजमालिने। जनार्दनाय श्रीशाय श्रीपते पीतवाससे गोविन्दाय नमो नित्यं नमो जलधिशायिने। नमः करालवक्त्राय नरसिंहाय नादिने शाकिने शीतवर्णाय शङ्खचक्रगदाभृते नमो वामनरूपाय यज्ञरूपाय ते नमः। नमो वराहरूपाय क्रान्तलोकत्रयाय च व्याप्ताशेषदिगन्ताय केशवाय नमो नमः। वासुदेव नमस्तुभ्यं नमः कैटभनाशिने लक्षालय सुरश्रेष्ठ नमस्ते सुरनायक। विष्णुर्देवादिदेवस्य प्रणामं येऽपि कुर्वते प्रजापतेर्जगद्धातुस्तेषामपि नमाम्यहं। समस्तभूतदेवस्य वासुदेवस्य धीमतः प्रणामं ये प्रकुर्वन्ति तेषामपि नमाम्यहं। तस्य यज्ञवराहस्य विष्णोरमिततेजसा प्रणामं ये प्रकुर्वन्ति तेषामपि नमाम्यहं। गुणानां हि निधानाय नमस्तेऽस्तु पुनः पुनः। कारुण्यम्बुधिने देव सर्वभक्तिप्रियाय च।